Hello, hi to everyone. I welcome you all to my channel Mantro. Today I am here with Kartavirya Arjuna mantra. This mantra is very powerful to get the lost items recovered very soon. Let's start. ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। ॐ कार्तवीर्यार्जुनो नमः राजबाहु सहस्रवन् तस्य स्मरणमात्रेण गतं नष्टं च लभ्यते। If you have liked this video, please do subscribe
and turn on the notification